सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा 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 यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् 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 सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति
शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम् सम्प्रदायस्य शास्त्राणां पठनं पाठनं तदा यथा रुचि यथा शक्ति कुर्यात् नियमपूर्वकम्